ఓం శ్రీ మాత్రే నమ ఈ స్తోత్రం స్మరించినంత మాత్రం చేత సకల భయాల నుండి రక్షణ కల్పిస్తుంది శత్రు సంహారం కలుగజేస్తుంది సమస్త ఆపదల నుండి రక్షిస్తుంది సౌభాగ్యం సంతోషం పాప నివారణ చేస్తుంది ఈ స్తోత్రాన్ని ఒకసారి శ్రద్ధగా జపించిన నవావరణ దేవతలను శ్రీ లలితాదేవిని పూజించిన ఫలితాందిస్తుందని ఫలశ్రుతి గర్భితానల శిఖాం सौः क्लीं कलां बिव्रतीं सौवर्णाम्भरदारिणीं वरसुधा धौतां त्रिनेत्रोज्ज्वलां वन्दे पुस्तकपाशमङ्कुशधरां स्रग्भूषितामुज्ज्वलां त्वां गौरीं त्रिपुरां परात्परकलां श्रीचक्रसञ्चारिणी ॐ ह्रीं श्रीं ऐं क्लीं सौ। ॐ नमः त्रिपुरसुन्दरी हृदयदेवी शिरोदेवी शिखादेवी कवचदेवी नेत्रदेवी अस्त्रदेवी कामेश्वरी भगमालिनी नित्यक्लिन्ने भेरुण्डे वह्निवासिनी महावज्रेश्वरी शिवदूती त्वरिते कुलसुन्दरी नित्ये नीलपताके विजये सर्वमङ्गले ज्वालामालिनी चित्रे महानित्ये परमेश्वर परमेश्वरी मित्रेशमयी षष्ठीशमयी उड्ढीशमयि चर्यानाथमयि लोपामुद्रामयी अगस्त्यमयी कालतापनमयी धर्माचार्यमयी मुक्तकेशीश्वरमयी दीपकलानाधमयी विष्णुदेवमयी प्रभाकरदेवमयी तेजोदेवमयि मनोजदेवमयि कल्याणदेवमयि वासुदेवमयि रत्नदेवमयि श्रीरामानन्दमयि अणिमासिद्धे लघिमासिद्धे गरिमासिद्धे महिमासिद्धे ईशित्वसिद्धे वशित्वसिद्धे प्राकाम्यसिद्धे भुक्तिसिद्धे इच्छासिद्धे प्राप्तिसिद्धे सर्वकामसिद्धे ब्राह्मी माहेश्वरी कौमारी वैष्णवी वाराही माहेन्द्री चामुण्डे महालक्ष्मी सर्वसंक्षोभिनि सर्वविद्राविनी सर्वाकर्षिणि सर्ववशङ्करी सर्वरञ्जनी सर्वोन्मादिनि सर्वमहाङ्कुशे सर्वकेचरी सर्वबीजे सर्वयोने सर्वत्रिकण्डे त्रैलोक्यमोहनचक्रस्वामीनी प्रकटयोगिनी कामकर्षिणी बुद्ध्याकर्षिणी अहंकाराकर्षिणी शब्दकर्षिणी स्पर्शकर्षिणी रूपकर्षिणी रहाकर्षिणी गंधाकर्षिणी चित्ताकर्षिणी धैर्याकर्षिणी स्मृत्याकर्षिणी नाकर्षिणी बीजाकर्षिणी आत्माकर्षिणी अमृताकर्षिणि शरीराकर्षिणि सर्वासा परिपूरकचक्रस्वामिनि गुप्तयोगिनि अनङ्गकुसुमे अनङ्गमेखले अनङ्गमदने अनङ्गमदनातुरे अनङ्गरेखे अनङ्गवेगिनि अनङ्गाङ्कुशे अनङ्गमालिनि सर्वसंक्षोभनचक्रस्वामिनि गुप्ततरयोगिनि सर्वसंक्षोभिनि सर्वविद्राविनि सर्वाकर्षिणि सर्वाह्लादिनि सर्वसम्मोहिनि सर्वस्तम्भिनि सर्वजृम्भिणि सर्ववशङ्करि सर्वरञ्जनि सर्वोन्मादिनि सर्वार्धसाधके सर्वसम्पत्तिपूरणि सर्वमन्त्रमयी सर्वद्वन्द्वक्षयङ्करि सर्वसौभाग्यदायकचक्रस्वामिनि सम्प्रदाययोगिनि सर्वसिद्धिप्रदे सर्वसम्पत्प्रदे सर्वप्रियङ्करि सर्वमङ्गलकारिणि सर्वकामप्रदे सर्वदुःखविमोचनि सर्वमृत्युप्रशमनि सर्वविघ्ननिवारिणि सर्वाङ्गसुन्दरि सर्वा सर्वसौभाग्यदायिनि सर्वार्धसाधकचक्रस्वामिनि कुलोत्तीर्णयोगिनि सर्वज्ञे सर्वशक्ते सर्वैश्वर्यप्रदायिनि सर्वज्ञानमयी सर्वव्याधिविनाशिनि सर्वधारस्वरूपे सर्वपापहरे सर्वानन्दमयी सर्वरक्षास्वरूपिणि सर्वेप्सितफलप्रदे सर्वरक्षाकरचक्रस्वामिनि निगभयोगिनी वशिनी कामेश्वरी मोदिनी विमले अरुणे जयिनी सर्वेश्वरी कौलिनी सर्वरोगहरचक्रस्वामिनी रहस्ययोगिनी बाणिनी चापिणि पाशिनी अङ्कुशिनि महाकामेश्वरी महावज्रेश्वरी महाभगमालिनी सर्वसिद्धिप्रदचक्रस्वामिनी श्रीश्री श्रीश्रीमहाभट्टारिके सर्वानन्दमयचक्रस्वामिनी परापररहस्ययोगिनी त्रिपुरे त्रिपुरेशी त्रिपुरसुन्दरी त्रिपुरवासिनी त्रिपुराश्री त्रिपुरमालिनी त्रिपुरासिद्धे त्रिपुराम्बा महात्रिपुरसुन्दरी महामहेश्वरी महामहाराज्ञि महामहाशक्ते महामहागुप्ते महामहाज्ञप्ते महामहानंद महा महामहाशे महा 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 चक्रनगर साम्राग्ण नमस्ते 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 नमः